श्रीमद्गुरुत्तमसदानतशिष्यवृन्द कल्याणदिव्यमहिमान्वितदेशिकेन्द्र कारुण्यसागर हिमालयसानुधीर कन्नूर्गुरो गणपते तव सुप्रभातम्। पुण्यात्मनश्च शिवरामतपस्वरूपं सारस्वतं हि तव जन्म शुभान्वितं च लोकोपकारकरणाप्तसुधन्यभाव कन्नूर्गुरो गणपते तव सुप्रभातम्। श्रीभावुनाम गुरुदत्तसुभाषिसूसी श्रीसिद्धरामकरकञ्ज भगोसि नित्यं श्रीलिङ्गमध्यगुरुजङ्गमवंशशोभिन् कन्नूर्गुरो गणपते तव सुप्रभातम्। शान्तिप्रवचनपरामृदगानमग्नाः सुस्वागतं तु भवते शुभदं वदन्ति शाखानिदेशवरनीडसुखोपविष्टाः कन्नूर्गुरो गणपते तव सुप्रभातम्। संसारसागरनिमग्नजनान् भयार्तान् त्वद्दिव्यपादयुगलार्पितमानसाभ्याम् उद्धृत्य पाहि महिमान्वितधृक्प्रसाद्य कन्नूर्गुरो गणपते तव सुप्रभातम्। वैराग्यभाग्यसमुदञ्चितशैवमूर्ते विश्वात्मभावविभवान्वितविश्वमूर्ते वेदार्थगर्भितवचस्मितशुभ्रमूर्ते कन्नूर्गुरो गणपते तव सुप्रभातम्। संसारघोरविपिने विचरज्जनांस्तां कामादिजन्तुनिवहैः परिपीड्यमानान् आर्तान् सदा करुणया परिरक्षतस्ते कन्नूर्गुरो गणपते तव सुप्रभातम्। श्रीभीमरङ्गनुतकृष्णसुदत्तनामाः काशीसुभद्रसुरसोऽनुगचन्द्रभागाः त्वां बन्धुभावकलिताननद्रष्टुकामाः कन्नूर्गुरो गणपते तव सुप्रभातम्। गर्भस्थ एव शिशुरुन्नतसत्यकीर्तिः वंशोन्नतिं सकलसज्जनरक्षणं च कर्तुं समर्थ इति त्वां प्रति सद्गुरूक्तिः कन्नूर्गुरो गणपते तव सुप्रभातम्। अध्यात्मग्रन्थपठनाभ्यासनेन नित्यं श्रीसिद्धराममघराजवचोऽमृताप्त्या देशाटनेन च निजानुभवाप्ततत्त्वं कन्नूर्गुरो गणपते तव सुप्रभातम्। श्रीसिद्धरामगुरुमानसभूविराजन् त्वक्त्वा विवाहविधिमादृतब्रह्मचर्य सन्न्यासयोगसुविचारितधीरभूस्त्वं कन्नूर्गुरो गणपते तव सुप्रभातम्। अध्यात्मबोधरतसन्ततशिष्यरक्ष शिष्योत्सवाय कृतशान्तिकुटीरवास सप्ताहनिर्वहणसम्भृततृप्तभाव कन्नूर्गुरो गणपते तव सुप्रभातम्। वीणामृदङ्गमुरळीरवयुक्तगीतैः भक्तिप्रपत्तिसमुदञ्चितबृन्दगीतैः त्वां सेवितुं शुभगता खलु भक्तवृन्द कन्नूर्गुरो गणपते तव सुप्रभातम्। मन्दारकुन्दहरिचन्दनपारिजातन् त्वत्पादकञ्जयुगलेऽर्पयितुं हि शिष्याः भक्त्या गता खलु कृताञ्जलयन् प्रफुल्लान् कन्नूर्गुरो गणपते तव सुप्रभातम्। गङ्गादिदिव्यचरिताम्बुशुभाभिषेकैः त्वत्पादयुग्ममविराजत पुण्यधामम् भक्तास्तु विश्वनुत सेवितुमागतास्ते कन्नूर्गुरो गणपते तव सुप्रभातम्। अज्ञानान्धकारसुविनाशन दिव्यतेज विज्ञानभास्कर सुचारितदीखरम्य विज्ञापः प्रकट सत्करुणालवालः कन्नूर्गुरो गणपते तव सुप्रभातम्। नित्यान्नदानरत निर्मलमानसाब्ज नित्यप्रबोधकृतशिष्य सुसंशयघ्न आनन्द नित्यसमदर्शन तत्स्वरूप कन्नूर्गुरो गणपते तव सुप्रभातम्। ये दिव्य सद्गुरु समर्थ महाप्रभुक्तिम् सम्भाव्य कान्ति सुपथे मुखरन्ति धीराः ते प्राप्नुवन्ति शुभमुत्तम पुण्यवन्तः कन्नूर्गुरो गणपते तव सुप्रभातम्। सुप्रभातमिदं स्तोत्रं सदानन्देन शास्त्रिणा गुरोर्दिव्यप्रसादेन कृतम् अष्टावधानिना।